हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। मातर्मे मधुकैडभग्निमहिषप्राणापहारोद्यमे हेला निर्मित धूम्रलोचनवधे हे चण्डमुण्डार्दिनी निःशेषीकृतरक्तबीजदनुजे नित्ये निशुम्भापहे शुम्भध्वंसिनि संहराशु दुरितं दुर्गे नमस्तेऽम्बिके। हरिः ओम् इति तन्त्रोक्तरात्रि सूक्तम्। विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयमिभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पाताति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणम् अहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैः उदारै देवी संस्तुता मोहयैतो दुराधर्ष असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ इति तन्त्रोक्तरात्रि सूक्तं सम्पूर्णम्। ॐ श्रीजगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। प्राधानिकरहस्यम्। राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः यतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हति आराध्यं यन्मया देव्याः स्वरूपं येन च द्विज विधिना ब्रूहि सकलं
यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवा वाच्यं नराधिप। सर्वस्याद्या महालक्ष्मीः त्रिगुणा परमेश्वरी लक्ष्यस्वरूपा सा व्याप्य कृष्णं व्यवस्थिता। मातुलिङ्गं गदाखेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि। सा भिन्नाञ्जनसङ्काशा दंष्ट्राङ्कितवरानना विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्रशिरखेटैः अलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजं। सा प्रोवाच महालक्ष्मी तामसी प्रमदोत्तमा नामकर्म च मे मातः देहि तुभ्यं नमो नमः। तां प्रोवाच महालक्ष्मीः तामसीं प्रमदोत्तमा ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्मणि ते ज्ञात्वा योधीते सोष्णुते सुखं। तामित्युक्त्वा महालक्ष्मीः स्वरूपमपरं नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ। अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यैव सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्बीजगर्भा चदीश्वरी। अथोवाच महालक्ष्मीर्महाकाळीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ। ब्रह्मन् विधे विरिञ्चेति धातरित्याह तं नरं श्रीपद्मे कमले लक्ष्मीः याह माता च तां स्त्रियं। महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च वदामि ते। नीलकण्ठं रक्तबाहुं श्वेतांगं चन्द्रशेखरं जनयामास पुरुषं महाकाली सितां स्त्रियं। सरुद्रशङ्करस्ताणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः सा स्त्री भाषाक्षरास्वरा। सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते। विष्णुकृष्णो हृषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा। एवं युवतयः सद्यः पुरुषत्वं प्रपेधिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विधो जनाः। ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं। स्वरया सह सम्भूय विरिञ्च्योण्डमजीजनत् बिभेद भगवान् रुद्रः तद्गौर्या सह वीर्यवान्। अण्डमध्ये प्रधानाधि कार्यजातमभूनृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पुपोष पालयामास
तल्लक्ष्म्या सह केशवः सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी निराकारा च साकारा सैव नानाभिधानभृत् नामान्तरैर्निरूप्यैषा नाम्ना नान्येन कुत्रचित् इति प्राधानिकरहस्यं सम्पूर्णम्। ॐ श्रीजगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। वैकृतिकरहस्यम्। ऋषिरुवाच त्रिगुणा तामसी देवी सात्विकी या त्रिधोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरेरुक्ता महाकाली तमोगुणा मधुकैटभनाशार्थं यां तुष्टा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशनदंष्ट्रा सा भीमरूपापि भूमिपा रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः खड्गबाणगदाशूल चक्रशङ्खभुषुण्डिभृत् परिघं कार्मुकं शीर्षं निश्च्योतद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरं सर्वदेवशरीरेभ्यो याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मीः साक्षान् महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजङ्घोरुन्मदा सुचित्रजघना चित्र माल्याम्बरविभूषणा चित्रानुलेपना कान्ति रूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाधःकरक्रमात् अक्षमाला च कमलं बाणोऽसि कुलिशं गदा चक्रं त्रिशूलं परशुः शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्मचापं पानपात्रं कमण्डलुः अलङ्कृतभुजा मेभिरायुधैकमलासनां सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरी देहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी दधौ चाष्टभुजा बाण मुसले शूलचक्रभृत् शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगासां निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयो पूज्ये पृष्ठतो मिथुनत्रयम् विरिञ्चिस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या हृषीकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेष्ठभुजा लक्ष्मीः
महतीति समर्चयेत्। अष्टादशभुजा चैषा यथा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तथा कालमृत्यु च सम्पूज्यौ सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी नवास्या शक्तयः पूज्या तथा रुद्रविनायकौ नमो देव्या इति स्तोत्रैः महालक्ष्मीं समर्चयेत्। अवतारत्रयार्चायां स्तोत्रमन्त्रास्तथाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजये जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैः गन्धपुष्पैस्तथाक्षतैः धूपैर्दीपैश्च नैवेद्यैः नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैः भक्तिभावसमन्वितैः वामभागे ग्रतो देव्या छिन्नशीर्षं महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरम् वाहनं पूजये देव्या धृतं येन चराचरं कुर्याच्च स्तवनं धीमां तस्या एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्धं तु न जपेत् जपं छिद्रमवाप्नुयात् प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापये जगद्धात्रीं मुहुर्मुहुरन्तर्धृतः प्रतिश्लोकं च जुहूयात् पायसं तिलसर्पिषा जुहूया स्तोत्रमन्त्रैर्वा चण्डिकाहे शुभं हविः भूयो नाम पदैर्देवीं पूजये सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्य चात्मनि सुचिरं भावयेदीशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेद्भक्त्या प्रत्यहं परमेश्वरी भुक्त्वा कामान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरी यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति वैकृतिकरहस्यं सम्पूर्णम्। ॐ श्री जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। मूर्तिरहस्यम्। ऋषिरुवाच नन्दा भगवती नाम या भविष्यति नन्दजा सा स्तुता पूजिता भक्त्या वशीकुर्या जगत्त्रयम् कनकोत्तमकान्तिः सा सुकान्ति कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाकुशपाशाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना
या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्या स्वरूपं वक्ष्यामि शृणु सर्वभयापहम् रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिं नारीवानुरक्ता देवी भक्तं भजेज्जनं वसुधेवमिशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्भावती स्थूलौ तावतीव मनोहरौ कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्पायये देवी सर्वकामदुघौ स्तनौ खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगीश्वरीति च अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम् इमां यः पूजयेद्भक्त्या सव्याप्नोति चराचरम् अधीतेय इमं नित्यं रक्तदन्त्या वपुस्तवम् तं सा परिचरे देवी पतिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभिस्त्रिफली विभूषिततनूदरी सुकर्कशसमोत्तुङ्ग वृत्तपीनघनस्तनी मुष्टिं शिलीमुखापूर्णं कमलं कमलालया पुष्पपल्लवमूलादि फलाढ्यं शाकसञ्चयं काम्यानन्तरसैर्युक्तं शुतृन्मृत्युज्वरापहम् कार्मुकं च स्फुरत्कान्ति बिभ्रति परमेश्वरी शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोका दुष्टदमनी शमने दुरितापदा उमा गौरी सती चण्डी कालिका सापि पार्वती शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन्नमन् अक्षयमश्नुते शीघ्रम् अन्नपानामृतं फलम् भीमापि नीलवर्णा सा दंष्ट्रा दशनभासुरा विशाललोचना नारी वृत्तपीनपयोधरा चन्द्रहासं च डमरुं पानपात्रं च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदा स्तुता तेजो मण्डलदुर्दर्शा भ्रामरी चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमणपाणी सा महामारीति गीयते इत्येता मूर्तयो देव्या याख्याता वसुधाधिप जगन्मातुश्चण्डिकाया कीर्तिता कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित्त्वया आख्यानं दिव्यमूर्तीनाम् अभीष्टफलदायकं तस्मात् सर्वप्रयत्नेन देवीं जपनिरन्तरं सप्तजन्माजितैर्घोरैः ब्रह्महत्या समैरपि पाठमात्रेण मन्त्राणां मुच्यते सर्वकिल्बिषैः देव्या ध्यानं मया ख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् इति मूर्तिरहस्यं सम्पूर्णम्। ॐ श्री जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। मातर्मे मधुकैडभग्निमहिषप्राणापहारोद्यमे हेला निर्मितधूम्रलोचनवधे हे चण्डमुण्डार्दिनी निःशेषीकृतरक्तबीजदनुजे
नित्ये निशुम्भापहे शुम्भध्वंसिनि संहराशु दुरितम् दुर्गे नमस्तेऽम्बिके। श्री दुर्गा सप्तश्लोकी। ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते। रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। मातर्मे मधुकैडभग्निमहिषप्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनवधे हे चण्डमुण्डार्दिने निःशेषीकृतरक्तबीजदनुजे नित्ये निशुम्भापहे शुम्भध्वंसिनि संहराशु दुरितं दुर्गे नमस्तेऽम्बिके। समर्पणम्। गुह्यातिगुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान्मयि स्थिरा।